ഹരി ഓം ശ്രീ ഗുരുഭ്യോ നമ. ശ്രീ സീതാലക്ഷ്മണ ഭരത ശത്രുഘ്നസമേത ശ്രീരാമചന്ദ്രസ്വാമിനേ നമോ നമ. ശ്രീമദ് വാൽമീകി രാമായണം സുന്ദരകാണ്ഡം ഏകചത്വാരിംശ സർഗ. അശോകവനഭംഗ. स च वाग्भिः प्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्मादेशादपक्रम्य चिन्तयामास वानरः अल्पशेषमिदं कार्यं दृष्टेयमसिदेक्षणा त्रीनुपायानतिक्रम्य चतुर्था इह लक्ष्यते न सामरक्षसु गुणाय कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते न चास्य कार्यस्य पराक्रमाधुरे विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीरा हिरणे हि राक्षसाः कथं चिनीयुयदि हाद्यमार्दवम् कार्ये कर्मणि निर्दिष्टे यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन सकार्यं कर्तुमर्हति न ह्येकसाधको हेतुः सत्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद सः समर्थोऽर्थसाधने ह्यैव तावत् कृतनिश्चयो ह्यहं यदि व्रजेयं प्लवयेश्वरालयं परात्मसम्मर्दविशेषतत्त्ववित्ततः कृतं स्यान्मम भर्तृशासनं कथं नु खल्वद्य भवे सुखागदं प्रसह्य युद्धं मम राक्षसैः सह तथैव खल्वात्मबलं च सारवत् समानयेन्मां चरणे दशाननः ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलप्रयायिनं हृदिस्थितं तस्य मदं बलं च वै सुखेन मत्वा किमद पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपममुत्तमं वनं नेत्रमनःकान्दं नानाद्रुतमदपायुधम् इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यति दशाननः ततो महाश्वासमहारथद्वीपं बलं समाधियेच्छति राक्षसाधिपः त्रिशूलकालाय सपट्टसायुधं ततो महद्युद्धमिदं भविष्यति अहं तु तैः संयदि चण्डविक्रमैः समेत्य रक्षोभिरसह्य विक्रमः निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि कवीश्वरालयम् ततो मारुतवक्रुद्धो मारुतिर्भीमविक्रमः ऊर्वेगेन महदा द्रुमान् चेप्तुमधारभत् ततस्तधनुमान् वीरो भजन् बभञ्ज प्रमदावनं मत्तद्विज समाभुष्टं नानाद्रुमलतायुधं तद्वदनं मदिते वृक्षैर्भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूव प्रियदर्शनं नानाशकुन्दविरुदैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्दैः क्लान्दद्रुमलतायुधं न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुला आवरणारेजोर्विह्वला इव तालताः लता गृहैश्चिदगृहैस्तनाशितैर्महोरगैर्व्याळमृगैश्च निर्धुतैः शिलागृहैरुन्मथितैस्तथा गृहैः प्रनष्टरूपं तदभून्महद्वनम् सविह्वला शोकलता प्रधाना वनस्थली शोकलता प्रधाना जाता दशास्य प्रमदावनस्य कवेर्बलाधि प्रमदावनस्यां सतस्य कृत्वार्थतेर्महाकविः महद्
വലീകം മനസോ മഹാത്മനഃ യുയുത്സുരേവോ ബഹുഭിർമഹാബലൈः ശ്രിയാ ജ്വലം സ്തോരണമാസിതഃ ഇത് ശ്രീമദ് രാമായണേ സുന്ദരകാണ്ഡേ ഏകചത്വാരിംശ സർഗഃ. ഹരേ ഹരേ രാമ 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 ഹരേ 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 കൃഷ്ണ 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 ഹരേ ഹരേ. സർവം ശ്രീകൃഷ്ണാർപ്പണമസ്തു.